कुशाश्वस्य महातेजाः सोमदत्तः प्रतापवान् सोमदत्तस्य पुत्रस्तु काकुत्स्थ इति विश्रुतः तस्य पुत्रो महातेजाः सम्प्रत्येष पुरीम् इमाम् परमप्रख्यः सुमतिर्नाम दुर्जयः इक्ष्वाकोस्तु प्रसादेन सर्वे वैशालिका नृपाः दीर्घायुषो महात्मानो वीर्यवन्तः सुधार्मिकाः इहाध्या रजनीम् एकाम् सुखम् स्वप्स्यामहे वयम् श्वः प्रभाते नरश्रेष्ठ जनकं जनकम् द्रष्टुमर्हसि सुमतिस्तु महातेज विश्वामित्रम् उपागतं श्रुत्वा नरवरश्रेष्ठः प्रत्यागच्छन् महायशाः पूजाम् च परमां कृत्वा सोपाध्यायः सबान्धवः प्राञ्जलिः कुशलम् पृष्ट्वा विश्वामित्रम् अथाब्रवीत् ब्रवीत् धन्योऽस्यम् यस्यमे यस्य मे विषयम् मुने सम्प्राप्तो दर्शनम् चैव नास्ति धन्यतरो मम हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे सप्तचत्वारिंशः सर्गः सम्पूर्णम्